शय्या विश्रामं पुनः द्वितीया मध्यममेखलायां भवाय देवाय नमः, सर्वाय देवाय नमः, ईशानाय देवाय नमः, पशुपतये देवाय नमः, रुद्राय देवाय नमः, उग्राय देवाय नमः, भीमाय देवाय नमः, महादेवाय नमः इत्यावाह्य मध्यमकुम्भे विश्वेश्वरं ध्यात्वा विश्वेशं माधवं ढुण्ढिं दण्डपाणिं च भैरवीं वन्दे काशीं गुहां गङ्गां भवानीं मणिकर्णिकाम्। विश्वेश्वराय नमः ध्यायामि। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराशिष्टभपुर्धराभ्यां गजेन्द्रकन्या वृषकेतनाभ्यां नमो नमः। शङ्कर पार्वतीभ्यां श्री विशालाक्षी समेत विश्वेश्वर स्वामिने नमः ध्यायामि। ध्यानं समर्पयामि। ॐ असुनीते पुनरस्मादिलक्षपणप्राणविहमोदिः पश्येम सूर्यमुत्तरं स्वस्ति। अमृतं वै प्राणः, अमृतमाप प्राणाय वेदास्थानमुपह्वयते। अस्मिन् कुम्भे ॐ भूः ॐ भुवः ॐ सुवः ॐ भूर्भुवस्वः भवान् कृष्णमूर्तये नमः, वेदपुरुषाय नमः, मध्ये विशालाक्षी समेत विश्वेश्वर स्वामिने नमः आवाहयामि। आसनं समर्पयामि। स्थापितो भव, वरदो भव, स्थिरो भव, सुमुखो भव, सुप्रसन्नो भव। प्रथमद्वारे ॐ अग्निर्नपामृत्तिकाः नक्षत्रं देवमिन्द्रियम् इदमनसा विचक्षणं हविरासञ्जुहोदनः यस्य भान्ति रश्मयो यस्य केतवः यस्य विश्वा भुवनानि सर्वाः स्वभक्तिकाभिरभिसम्मसानः अग्निर्नो देवः सुविदे ददातु। नक्षत्रमण्डलाय नमः। ॐ ग्रीष्मो हेमन्तमुतनो वसन्तशरद्वर्षा सुविदन्नो अस्तु। तेषां ऋतूनां विंशतिशारदानां निवाता अभये स्यामः। ऋतुमण्डलाय नमः। संवत्सरो देवानां पुनीतेः आत्मा परमात्मा विश्रिताः। संवत्सरमण्डलाय नमः। सङ्केत कलशायै नमः। ॐ भूः ॐ भुवः ॐ सुवः ॐ भूर्भुवस्सुवः। अस्मिन् कुम्भे तत्तद्देवतान् आवाहयामि, स्थापयामि, पूजयामि। आवाहितो भव, वरदो भव, सुमुखो भव, सुप्रसन्नो भव, अवकुण्ठितो भव, स्थिरासनं कुरु। आवाहितकलशस्य नमः। हस्ते स्वर्गं समर्पयामि। ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। आद्यं परिकल्पयामि। त्रीणि विष्णुर्भोगाभ्यः यतो धर्माणि धारयन्। आद्यं समर्पयामि। आपः पुनन्तु पृथिवी, पृथिवी भूता पुनातु मा, पुनन्तु ब्रह्मणस्पति ब्रह्मभूता पुनातु मा। हृदयाचमनीयं समर्पयामि।